गुड मॉर्निंग एवरीबडी, माई सेल्फ इज प्रोफेसर डॉक्टर राजेंद्र देशपांडे. वी आर इन द आयुर्वेद कॉलेज डिग्री प्राधिकरण पुणे 44. टुडे इज द 15th of February 2017. द डे इज वेनसडे. विथ मी इज संहिता एक्सपर्ट डॉक्टर योगिता जमदाडे मैडम. वी बोथ हैव टेकन द प्रोजेक्ट अष्टांग हृदय, दैट इज वाग्भट चैंटिंग ऑफ श्लोकाज इन अ सिंगिंग मैनर. वी बिलीव दैट संधि विग्रह इज इसेंशियल फॉर अंडरस्टैंडिंग, but chanting of the shlokas in singing manner will be best to remember the shlokas permanent for our whole life. Today we will start Ashtanga Hrudaya Sutra Sthan chapter number 5, that is Drava Dravya Vijnaniya. Panchamo Adhyayaha Athato Drava Dravya Vijnaniyam Adhyayam Vyakhyasyamaha Itihasmahu Radrayadayo Maharshayaha अथतोये वर्गः. जीवनं तर्पणं हृद्यं लादी बुद्धि प्रबोधनं तनु अव्यक्तरसमृष्टं शीतं लघ्वमृतोपमं गंगां मुनभसो भ्रष्टं स्पृष्टं त्वर्केन्दुमारुतैः हिताहितत्वे तद्भूयो देशकालावपेक्षते येनाभिमृष्टममलं शाल्यन्नं राजते स्थितम् अक्लिन्नम् अविवर्णम् च तत्पेयम् गाङ्गमन्यथा सामुद्रम् तन्न पातव्यम् मासात् अश्वयुजाद्विना ऐन्द्रम् अम्बुसुपात्रस्थम् अविपन्नम् सदा पिबेत् तदभावे च भूमिष्ठम् अन्तरिक्षानुकारियत् तदभावे च भूमिष्ठम् अन्तरिक्षानुकारियत् शुचि पृथ्वसितश्वेते देशेर्पवनाहतम् न पिबेत् पङ्कशैवाल तृणपर्णाविलासृतम् सूर्येन्दुपवनादृष्टम् अभिवृष्टम् घनम् गुरु फेनिलम् जन्तुमत्तप्तन् दन्तग्राह्यतिशैत्यताः अनार्तवम् च यद्दिव्यम् आर्तवम् प्रथमम् च यत् लूतारितन्तुविन्मूत्र विषसंश्लेषदूषितम् पश्चिमोदिवाशिग्रवहा याश्चामलोदकाः पथ्याः समासात्तानद्यो विपरीतास्ततोऽन्यथा उपलास्फालनाक्षेप विच्छेदैखेदितोदकाः हिमवन्मलयोद्भूताः पथ्यास्ता एव च स्थिराः कृमिश्लीपदरुत्कण्ठ शिरोरोगान् प्रपूर्वते प्राच्यावन्त्यपरान्तोत्था दुर्नामानी महेन्द्रजाः उदरश्लीपदातङ्कान् सय्यविन्ध्योद्भवा पुनः पुष्ठपाण्डुशिरोरोगान् दोषज्ञापारियातृजाः बलपौरुषकारिण्यः सागराम्भस्य दोषकृत् विद्यात्कूपतडागादीन् चाङ्गलानूपशैलताः नाम्बुपेयम् अशक्त्या वा स्वल्पम् अल्पाग्निगुल्मिभिः पाण्डूदरातिसारार्षो ग्रहणीशोषशोधिभिः ऋते शरत्निधागाभ्यां पिबेत् स्वस्थोऽपि चाल्पशाः समस्थूलकृशाभुक्त मध्यान्त प्रथमाम्बुपाः शीतं मदाते अक्लानी मूर्छा छर्दी श्रमभ्रमान् तृष्णोष्णदाह पित्तास्र विषाण्यम्बूनि यच्छति दीपनं पाचनं कण्ठ्यं लघूष्णं वस्तिशोधनं हिद्मात्मानानि लश्लेष्म सद्यशुद्धि न वज्ज्वरे कासामपि न सश्वास पार्श्वरुक्षु च शस्यते अनभिष्यन्दी लघु च तोयं पतितशीतलं पित्तयुक्ते हितं दोषे युषितं तत्त्रिदोषकृत् नारिकेलोदकं स्निग्धं स्वादुवृषं हिमं लघु तृष्णापित्तानिलहरन् दीपनं वस्तिशोधनं वर्षासु दिव्यनादेये परं तोये वरावरे इति तोयवर्गः अथ क्षीरवर्गः स्वादुपाकरसं स्निग्धम् ओजस्सन्धातुवर्धनम् वातपित्तहरं वृष्यं श्लेष्मलं गुरुशीतलं प्रायः पयः अत्र गव्यन्तु जीवनीयौ रसायनं
शतक्षीण हितं मेद्यं बल्यं सन्न्यकरं सरं श्रमभ्रममदा लक्ष्मी श्वासकासाति तृक्षुदाः जीर्णज्वरं मूत्रपृच्छं रक्तपित्तैः च नाशे हितं अत्यग्न्यनिद्रेभ्यो गरीयो माहिषं हिमम् अल्पाम्बुपान व्यायाम कटुतिक्ताशनैर्लघु आजव शोषज्वरश्वास रक्तपित्तातिसारजित् ईषदृक्षोष्णलवणम् औष्टकन्दीपन लघु शस्तं वातकपानाः कृमिशोपोदरार्षसाम् मानुषं वातपित्तासृ अभिघाताक्षिरोगजित् तर्पणाश्चोतनैर्नस्ये अरुद्यन्तूष्णमाविकम् वातव्याधिहरं हिद्मा श्वासपित्तकफप्रदम् हस्तिन्यास्तैर्यकृबाढम् उष्णं त्वैकशफं लघु शाखावातहरं साम्ल लवणञ्जडताकरम् पयोभिषन्दि गुर्वामं युक्त्याश्रुतमतोऽन्यथा भवेद्गरीयोऽतिश्रुतं धारोष्णम् अमृतोपमम् अम्लपाकरसङ्ग्राही गुरुष्णन्दधिवातजित् मेधशुक्रबलश्लेष्म पित्तरक्ताग्निशोपकृत् रोचिष्णुशस्तम् अरुचौ शीतके विषमज्वरे पीनसे मूत्रकृच्छे च रुक्षन्तु ग्रहणीगदे नैवाद्यान्निशीनैवोष्णौ वसन्तोष्णशरत्सुन नामुद्गसूपन्नाक्षोद्रन् तन्नाघृतसितोपदम् न चानामलकन्नापि नित्यन्नो मन्दमन्यथा ग्रासृपित्तविसर्प कुष्ठपाण्डुभ्रमप्रदम् तक्रं लघुकषायाङ्ग्लं पीपनं कफवातजित् शोफोदराशो ग्रहणी दोषमुद्रग्रहारुचिः प्लीहगुल्मवृतौ व्यापत् करपाण्ड्वामयाञ्जये तद्वन्मस्तु सरंस्रोतशोधिविष्टम्बजित् लघु नवनीतं नवं मृष्यं शीतं वर्णबलाग्निकृत् सङ्ग्राहि वातपित्तासृ क्षयार्षोर्वितकासजित् क्षीरोद्वन्तु सङ्ग्राहि रक्तपित्ताक्षिरोगजित् शस्तं धीस्मृतिमेधाग्नि बलायुश्चुक्रचक्षुषाम् बालबुद्धप्रजाकान्ति सौकुमार्यस्वरार्थिनां क्षतक्षीणपरीसर्प शस्राग्निग्लपितात्मनां वातपित्तविषोन्माद शोषालक्ष्मीज्वरापहं स्नेहानामुत्तमं शीतं वयसस्थापनं परं सहस्रवीर्यं विधिभिर्कृतं सकर्म सहस्रकृत् मदापस्मारमूर्च्छाय क्षीरकर्णाक्षियोनिजान् पुराणञ्जयति व्याधीन् व्रणशोधनरोपणम् बल्याः किलाटपीयूष कुर्चिकामोरणादयाः शुक्रनिद्राकपकरा विष्टम्भीगुरुदोषलाः गव्ये क्षीरघृते श्रेष्ठे निन्दिते चाविसम्भवे इति क्षीरवर्गाः अथेक्षुवर्गाः इक्षोऽसरो गुरुस्निग्धो ब्रूहणकफमुद्रकृत् ऋष्यशीतोऽस्रपित्तघ्नः स्वादुपाकरसोरसाः मूलाग्रजन्तुजग्दादि पीडनान्मलसङ्करात् किञ्चित्कालं विद्युत्या च विकृतिं याति यान्त्रिकाः विदाहि गुरुविष्टम्भि तेनासौ तत्र पौण्ड्रकाः शैत्यप्रसादमाधुर्यैर्वरस्तम् अनुवांशिकाः शतपर्वककान्तार नैपालाद्यास्ततः क्रमात् सक्षारा सकषायाश्च सोष्णा किञ्चिद्विदायिनाः पाणितं गुर्वभिष्यन्दि जयकृत्मूत्रशोधनं नातिश्लेष्मकरोऽधौत सृष्टमुद्रशकृद्गुडाः प्रभूतकृमिमज्जासृ मेदो मांसकोपराः हृद्यपुराणपथ्यश्च नवश्लेष्माग्निसादकृत् वृषाः क्षीणशतहिता रक्तपित्तानिलापः मत्स्यण्डिकाखण्डसीतः क्रमेण गुणवत्तमाः तद्गुणादिक्तमधुरा कषायासशर्करा दाहतृच्छर्दिमूर्च्छासृ पित्तघ्न्याः सर्वशर्कराः
शर्करेषु विकाराणां फाणितञ्च वरावरे चक्षुषं छेदि तृष्लेष्म विषहिद्मा स्रपित्तनु मेहकुष्ठकृमिच्छर्दि श्वासकासाति सारजि व्रणशोधनसन्धान रूपणं वातलं मधु वृक्षं कषाय मधुरं तत्तुल्या मधुशर्करा उष्णम् उष्णार्तम् उष्णे च युक्तं चोष्णैर्निहन्ति तत् प्रच्छदने निरुहे च मधूष्णं न निवार्यते अलब्धपाकमाश्वेव तयोर्यस्मात् निवर्तते इति इक्ष्वर्गः अथ तैलवर्गः तैलं स्वयोनिवत्तत्र मुख्यं तीक्ष्णं व्यवाय च त्वग्दोषकृतचक्षुषं सूक्ष्मोष्णं कफकृत्न च कृशानां गृहणायालं स्थूलानां कर्षनाय च बद्धवित्कं कृमिघ्नाय च संस्कारात् सर्वरोगजे सतिक्तोषणमैरण्डन् तैलं स्वादूसरं गुरु वद्मगुल्मानिलकफान् उदरं विषमज्वरं वृक्षोऽहौ च कटिगूह्य ओष्ठपृष्ठाश्रयो जये तीक्ष्णोष्णं पिच्छिलं विस्रं रक्तैरण्डोद्भवं त्वति कटुष्णं सार्षपं तीक्ष्णं कफशुक्रानिलापहं लघुपित्तास्रकृत्कोठ उष्ठार्षो व्रणजन्तुजित् आक्षं स्वादुहिमङ्केशं गुरुपित्तानिलापहं नात्युष्णं निम्बजं तिक्तं कृमिकुष्ठकफप्रणुत् उमाकुसुम्भजं चोष्णं त्वग्दोषकफपित्तकृत् वसामज्जा च वातग्नौ बलपित्तकफप्रदौ मांसानुगस्वरूपौ च विद्यात्मेदोपिताविव इति तैलवर्गः अथ मध्यवर्गः दीपनं रोचनं मद्यं तीक्ष्णोष्णं तुष्टिपुष्टिदं सस्वादुतिक्तकटुकम् अम्लपाकरसं सरम् सकषायं सरारोग्य प्रतिभावर्णकृत्लघु नष्टनिद्रातिनिद्रेभ्यो हितं पित्तास्रदूषणं कृशस्थूलहितं वृक्षं सूक्ष्मं स्रोतो विशोधनं वातश्लेष्महरं युक्त्या पीतं विषवदन्नथा कुरु तद्दोषजननं नवं जीर्णमतोऽन्यथा पेयं नोष्णोपचारेण न विरिक्तक्षुधातुरैः नात्यर्थतीक्ष्णमृद्वल्पसंभारं कलुषं न च कुल्मोदरार्षोग्रहिणी शोषधृत्स्नेहनी गुरुः सुरानिलग्निमेदोऽसृक् स्तन्यमूद्रकफावहा तद्गुणावारुणी रुद्या लघुस्तीक्ष्णानि हन्ति च शूलकासवमिश्वास विबन्धात्मानपीनसान् नातितीव्रमदालघ्वी पथ्या वैभीतकी सुरा व्रणे पाण्ड्वामये कुष्ठे न चात्यर्थं विरुध्यते विष्टम्भिनीयवसुरा गुर्वीरुक्षातिदोषला यथा द्रव्यगुणोरिष्ट सर्वमुद्यगुणाधिकाः ग्रहणी पाण्डुकुष्ठार्ष शोफशोषोदरज्वरान् हन्ति गुल्मं कृमिप्लीन्न कषाय कटुवातलाः माध्विकं लेखनं हृद्यं नात्युष्णं मधुरं सरम् अल्पपित्तानिलं पाण्डुमेहाशकृमिनाशनम् अस्मात् अल्पान्तरगुणं खाजुरं वातलं गुरु शार्करसुरभिस्वादु हृद्यो नातिमदो लघु सृष्टमुत्रशकृद्वातो गौडस्तर्पणदीपनाः वातपित्तकरसीदु स्नेहश्लेष्मविकारः मेदशोफदरार्षोघ्नस्तत्र पक्वरसोवराः छेदि मध्वासवस्तीक्ष्णो मेहपीनसकासजित् रक्तपित्तकफोत्लेदि शुक्तं वातानुलोमनं रुषोष्णतीक्ष्णरुक्षाम्लं हृद्यं रुचिकरं सरम् दीपनं शिशिरस्पर्शं पाण्डुदृक्कृमिनाशनम् उडेक्षु मध्यमात्विक शुक्तं लघु यथोत्तरं कन्दमूलफलाद्यं च तद्वद्विद्या तदासुतं शाण्डाकी चासुतं चान्यत् कालाम्लं रोचनं लघु
धान्यां लम्बेति तीक्ष्णोष्णं पित्तकृत्स्पर्शशीतलं शमक्लमहरं रुच्यं दीपनं वस्तिशूलनु शस्तम् आस्थापने हृद्यं लघुवातकपापहम् एभिरेव गुणे युक्ते सौवीरकतुशोदके कृमिरुद्रोगगुल्माश पाण्डुरोगनिबर्हणे ते क्रमाद् वितुषैः विद्या ते क्रमाद् वितुषैर्विद्या सतुषैश्च यवैकृते मूत्रं गोजामि महिषी गजाश्वोष्ट्रखरोद्भवम् पित्तलं रुक्षतीक्ष्णोषं लवणानुरसं कटु कृमिशोफोदरानाः शूलपाण्डुकफानिलान् गुल्मारुचि विषश्वित्र कुष्ठार्शांसि जयेत् लघु तोयक्षीरेक्षु तैलानां वर्गैर्मद्यस्य च क्रमान् इति द्रवैकदेशोऽयं यथा शूलम् उदारुताः इति श्रीवैद्यपतिसिंहगुप्तसूनु श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायां सूत्रस्थाने द्रवद्रव्यविज्ञानियो नाम पञ्चमोऽध्यायः. So my dear friends, now we will start Ashtanga Rudaya Sutrasthana, chapter number 6, that is Anna Swarupa Vijnaniya. I request once again Dr. Yogita Jamdani Madam to chant the shlokas in a singing manner, to memorize these shlokas by heart. Shashto Dhyayaha Athato Anna Swarupa Vijnaniyam Adhyayam Vyakhyasyamaha इतिहस्माहु रातयादयो महर्षयाः अथ शूकधान्यवर्गाः रक्तो महासकलम स्तूर्णकर्षकुनावृताः सारामुखो दीर्घशुको रौद्रशूकसुगन्धिकाः पुण्ड्रपाण्डुपुण्डरीकः प्रमोदो गौरसारिवो काञ्चनो महिषशूको दूषकः कुसुमाण्डकाः लाङ्गलालोहवालाख्या कर्दमाशीतवीरुकाः पतङ्गास्तपनीयाश्च ये चान्ये शालयाशुधाः स्वादुपाकरसा स्निग्धा दुःशाबद्धाल्पवर्चसाः कषायानुरसा पथ्या लघवो मूत्रलाहिमाः शूकजेषु वरस्तत्र रक्तस्तृष्णात्विदोषः महास्तमनुकलमस्तं चाप्यनुततः परे यवकायहायनापांसु बाष्पनैषदकादयाः स्वादूष्णागुरवस्निग्धा पाकेम्लाश्लेष्मपित्तलाः सृष्टमूत्रपुरीशाश्च पूर्वं पूर्वञ्च निन्दिताः स्निग्धो ग्राही लघुस्वादु स्थितोशघ्नस्थिरोहिमाः षष्टिको व्रीहिषु श्रेष्ठो गौरश्चासीत गौरताः ततः क्रमान् महाव्रीहि कृष्णव्रीहि जतुमुखाः कुक्कुटाण्डकलावाख्या पारावतकशूकराः वरकोद्दालकज्ज्वाल चीनशारददर्दुराः गन्धनाः कुर्विन्दाश्च गुणैरल्पान्तराः स्मृताः स्वादुरम्लविपापोऽन्यो व्रीहि पित्तकरो गुरुः बहुमूत्रपुरीशोष्मा त्रिदुषस्त्वेव पाटलाः कङ्गुकोद्रवनिवार श्यामाकादीमल्लघु तृणधान्यं पवनकृत् लेखनं कफपित्तरुद् भग्नसन्धानकृत्तत्र प्रियं कुर्बृहणी गुरुः कोरदूषापरं ग्राही स्पर्शे शीतो विशापः वृक्षशीतो गुरुस्वादु सरो विड्वातकृत्यवाः वृष्यास्तैर्यकरो मूत्र मेदपित्तकपाञ्जये पीनसश्वासकासोरु स्तम्भकण्ठत्वगामयान् न्यूनो यवाद् अनुयवः वृक्षोष्णो वंशजो यवाः वृष्याशीतो गुरुस्निग्धो जीवनो वातपित्तः सन्धानकारी मधुरो गोधूमस्तैर्यकृत्सराः पथ्यानन्दीमुखी शीता कषाय मधुरा लघुः इति शूकधान्यवर्गाः अथ शिम्बिधान्यवर्गाः मुद्गाढकीमसुरादि शिम्बिधान्यं विबन्धकृत् कषायं स्वादुसङ्ग्राही कटुपाकं हिमं लघुः
मेदश्लेष्मास्रपित्तेषु हितं लेपोपसेकयोः वरोत्रमुद्गोल्पचलः कलास्त्वतिवातलाः राजमाशो निलकरो वृक्षो बहुशकृद्गुरुः उष्णाकुलत्था पाकेम्लः शुक्राश्मश्वासपीनसान् कासार्षकफवातांश घ्नन्ति पित्तास्रतः परम् निष्पावो वातपित्तास्र स्तन्यमूत्रकरो गुरु सरोविदाहि दृक्शुक्र कफशोफ विशापः माशस्निग्धो बलश्लेष्म मलपित्तकरसर गुरुष्णो निलः स्वादु शुक्रबुद्धिविरेककृत् फलानि माशवद्विद्यात् काकाण्डोलात्मगुप्तयोः उष्णस्वच्छो हिमस्पर्शे केशो बल्यस्तिलो गुरुः अल्पमूत्रः कटुपाके मेधाग्निकफपित्तकृत् स्निग्धोमा स्वादुतिक्तोष्णा कफपित्तकरी गुरुः दृक्शुक्ररुत्कटुपाके तद्वद्बीजं कुसुम्भजम् माशोत्र सर्वेष्वरो यवकशूकजेषु च नवं धान्यमभिष्यन्ति लघुसंवत्सरोषितम् शीघ्रजन्म तथा सुप्यं निस्तुषं युक्तिभर्जितम् इति शिम्बिधान्यवर्गाः अथ कृतान्न पक्वान्नवर्गाः मण्डपेयाविलेपीनां ओदनस्य च लाघवम् यथा पूर्वं शिवस्तत्र मण्डो वातानुलोमनः तृग्लानि दोषशेषघ्ना पाचनो धातु साम्यकृत् स्रोतो मार्दवकृत्स्वेदी सन्धुक्षयति च अनलम् सॉरी स्रोतो मार्दवकृत्स्वेदी सन्धुक्षयति च अनलम् शुतृष्णाग्लानि दौर्बल्य कुक्षीरोगज्वरापहा मलानुलोमनी पथ्या पेयादीपनपाचनी विलेपीग्राहिणी रुद्या तृष्णाग्निदीपनीता व्रणाक्षीरोगसंशुद्ध दुर्बलस्नेहपायिना सुधौतप्रसृतस्विन्नो अत्यक्तोष्मा चोदनोलुः यश्चाग्नेयौषधक्वाथ साधितो दृष्टतण्डुलाः विपरीतो गुरुः क्षीरमांसाद्यैर्यश्च साधिताः इति द्रव्यक्रियायोगं मानाद्यैः सर्वमादिशेत् रुहणप्रीणनो वृषश्चक्षुषो व्रणहारसाः मौद्गस्तु पथ्यसंशुद्ध व्रणकण्ठाक्षिरोगिणा वातानुलोमी कौलत्थो गुल्मतूनीव्रतूनिजित् तिलपिण्याकविकृतिः शुष्कशाकं विरूढकं शाण्डाकीवटकं दृग्नं दोषलं ग्लपनं गुरु रसाला ब्रह्मणी वृष्या स्निग्धा बल्या रुचिप्रदा श्रमशुत्रुटक्लमहरं पानकं प्रीणनं गुरु विष्टम्बीमूत्रलं हृद्यं यथा द्रव्यगुणं चयत् सॉरी यथा द्रव्यं गुणं चत लाजास्तृच्छदिति सार मेहमेदकफच्छिदाः कासपित्तोपशमना दीपनालघवो हिमाः ऋथुका गुरवो वल्याः कफविष्टम्भकारिणः धानाविष्टम्बिनी रुक्षा तर्पणी लेखनी गुरुः सक्तवो लघव शुत्रुश्रमनेत्रामय व्रणान् घ्नन्ति सन्तर्पणः पानात् सद्य एव बलप्रदाः नोदकान्तरयतात्न द्विर्ननिशायां न केवलान् न भुक्त्वा न द्विजेश्चित्त्वा सक्तुन् अद्यात्न वाबहून् वेसवारो गुरुस्निग्धो बलोपचयवर्धनाः मुद्गारिजास्तु गुरवो पिण्यापो ग्लपनो वृक्षो विष्टम्बी दृष्टिदूषणाः वेसवारो गुरुस्निग्धो बलोपचयवर्धनाः मुद्गादिजास्तु गुरवो यथा द्रव्यगुणानुगाः कुकूलकर्परभ्राष्टकन्द्वाङ्गारविपाचितान् एकयोनिं लघुवित्यात् अपुपानुत्तरोत्तरम् इति कृतान्न पक्वान्न वर्गाः अथ मांसवर्गाः
हरिणेन कुरंग ऋष गोकर्ण मृग मातृकाः शश शंबर चारुष्क शरभाद्या मृगा स्मृताः लाववार्तीक वार्तीर रक्त वर्म ककोभा लाववार्तीक वर्तीर रक्त वर्म ककुकुभा कपिंजलोप चक्राख्य चकोर गुरु बाहवा बाहवाः वर्तको वर्तिका चैव तित्तिरी क्रकरः शिखी ताम्रचूडाख्य बकर गोनर्द गिरिवर्तिकाः तथा शारपदेन्द्राभ वरटाद्याश्च विष्किराः जीवं जीवकदात्युः भृङ्गाव शुकसारिकाः लट्वा कोकिल हारीत कपोत चटकादयाः प्रतुदहाभेक गोदाही स्वाविवताद्याभिलेशयाः गोखराश्वतरोष्ट्र अश्वदीपी सिंहर्षवानराः मार्जार मूषक व्याघ्र ऋक बभ्रूत रक्षवाः लोपाक जम्बुकश्चेन चाशवान्ताद वायसाः शशग्नीभास कुरर रुद्रो लोक पुलिङ्गकाः धूमिका मधुहा चेति रसहा मृगपक्षिणाः वराह महिषन्यंकु पुरुरोहित वारणाः सुमरश्च मरः खड्गो कवयश्च महामृगाः हंससारस कादम्ब बक कारण्डवप्लवाः बलाकोत्क्रोश चक्राव मद्भूक्रमजादयोपचराः मत्स्यारोहित पाठीन कूर्म कुंभीर कर्कटाः शुक्तिशंखोद्र शंबूक शफरी वर्मिचंद्रिकाः चुलूकी नक्रमकर शिशुमारति मिंगिलाः राजी चिलचिमाद्याश्च मांसमित्याहुरष्टधा मृग्यं वैश्किरिकं किञ्च प्रातुदंश्च विलेशयं प्रासहञ्च महामृग्यम् अप्चरं मात्स्यमष्टधा योनिष्वजाविव्यामिश्र गोचरत्वादनिश्चिते आद्यान्ताजाङ्गलानूपा मध्यौ साधारणौ स्मृतौ तत्र बद्धमलहाशीता लघवो जाङ्गलाहिताः पित्तोत्तरे वातमध्ये सन्निपाते कफानुगे दीपनः कटुकः पाके ग्राही रुक्षो हिमशशाः ईषत् उष्ण गुरु स्निग्धा गृहणा वर्तकादयाः तित्तिरीस्तेष्वपि वरौ मेदाग्नि बलशुक्रकृत् ग्राही वर्ण्यो निलोद्रिक्त सन्निपात हरः परम् नातिपथ्या शिखीपथ्या श्रोत्रस्वरवयो दृशां तद्वच्च कुकुटो वृषः ग्राम्यस्तुश्लेष्मलो गुरुः मेदानलकरारुध्या प्रकरासोपचक्रकाः गुरुसलवणा काण कपोतः सर्वदोषकृत् चटकः श्लेष्मला स्निग्धा पातघ्ना शुक्रला परम् गुरुष्णस्निग्धमधुरा वर्काश्चातो यथोत्तरम् मूत्रशकृत्कृतो वल्ल्या वातघ्ना कफपित्तलाः शीता महामृगास्तेषु त्वव्यादप्रसहा पुनाः लवणानुरसः पाके कटुका मांसवर्धनाः जीर्णार्षो ग्रहणी दोष शोषातानां परं हिताः नातिशीतगुरुस्निग्धं मांसमाजम् अदोषलम् शरीरधातुसामान्यात् अनभिष्यन्ति ब्रूहणम् विपरीतमतो नेयम् आविकं ब्रूहणं गुरुतु तत् विपरीतमतो नेयम् आविकं ब्रूहणन्तु तत् शुष्ककासश्रमात्यग्नि विषमज्वरपीनसान् कार्शं केवलवातांश्च गोमांसं सन्नियच्छति उष्णोगरीयान् महिष स्वप्नदाढ्य बृहत्वकृत् तद्वद्वराहश्रमः रुचिशुक्रबलप्रदाः मत्स्याः परं कफकराः चिलिचीमस्य दोषकृत् लावरोहितगोधेणा स्वे स्वे वर्गे वराः परम्
मांसं सद्योहतं शुद्धं वयस्संश्च भजेत् प्रत्यजेत् मृतं कृशं भृशं मेद्यं व्याधिवारि विशेरहतम्। पुंस्त्रियो पूर्वपश्चार्धे गुरुणी गर्भिणी गुरुः लघुर्योषिच्चतुष्पात्सु विहंगेषु पुनः पुमान् शिरस्कन्दोरुपृष्ठस्य कट्याः सक्नोश गौरवम् तथा मुपक्वाशयोः यथा पूर्वं विनिर्दिशे शोणितप्रभृतीना च धातूनाम् उत्तरोत्तरम् मांसाद्गरीयो वृषण मेढ्रगुक्कयकृद्बुदम् इति मांसवर्गाः। अथ शाकवर्गः। शाकं पाठाशटी सुषा सुनिषण्ण सतीनजं त्रिदोषग्नं लघुग्राही सराजक्षववास्तुकं सुनिषण्णोऽग्निकृद्वृष्यस्तेषु राजक्षव परं ग्रहण्यर्षो विकारघ्ना वर्चो वेदी तु वास्तुकम् हन्ती दोषत्रयं पुष्टं वृष्या सोष्णारसायनी काकमाची सरास्वर्या चाङ्गेर्यम्लाग्निदीपनी ग्रहण्यर्षो निलश्लेष्म हितोष्णाग्राहिणी लघु पटोलसप्तलारिष्ट शाङ्गेष्टावल्गुजामृताः वेत्राग्रबृहती वासा कुतिली तिलपर्णिकाः मण्डूकपर्णिकर्कोट कारवेल्लकपर्पटाः नाडीकलाय गोजिह्वा वार्ताकं वनदिक्तकं करीरङ्कुलकन्नन्दी कुचेलाशकुलादनी कटिल्लं केबुकं क्षीतं सकोशातककर्कशम् तिक्तं पाके कटुग्राही वातलङ्कफपित्तजित् हृद्यं पटोलं कृमिनुत् स्वादुपाकं रुचिप्रदम् पित्तलं दीपनं भेदि वातघ्नं बृहति द्वयं रुशन्तु वमिकासघ्नं रक्तपित्तहरं परम् कारवेल्लं सकटुकं दीपनं कफजित्परम् वार्ताकनकटुतीक्ष्णोष्णं मधुरं कफवातजित् सक्षारमग्निजननं हृद्यं रुच्यमपित्तलम् करीरमात्मानकरं कषायं स्वादुतिक्तकं कोशातकावल्भुजकौ भेदिनौ अग्निदीपनौ तण्डुलीयो हिमो वृक्ष स्वादुपाकरसो लघु मदपित्तविषास्रघ्ना मुज्जातं वातपित्तजित् स्निग्धं शीतं गुरुस्वादु गृहणं शुक्रकृत्परम् गुर्वीसरात् पालङ्क्या मदग्नी चाप्युपोदका पालङ्क्यावत्स्मुतश्चञ्छु स तु सङ्ग्रहणात्मकाः विदारी वातपित्तग्नी मूत्रला स्वादुशीतला जीवनी गृहणी कण्ठ्या गुर्वी वृषा रसायनं चक्षुषा सर्वदोषग्नी जीवन्ती मधुराहिमा कुष्माण्डतुम्बकालिङ्ग कर्कारवेर्वारुतिण्डिशं तथा त्रपुसचीनाक चिर्वटं कफवातकृत् वेदिविष्टम्भ्यभिष्यन्ति स्वादुपाकरसं गुरु वल्लीफलानां प्रवरं कुष्माण्डं वातपित्तजे वस्तिशुद्धिकरं वृष्यं त्रपुसं त्वतिमूत्रलम् तुम्बं वृक्षकरं ग्राहि कालिङ्गैर्वारुचिर्वटम् बालं पित्तहरं शीतं विद्यात्पक्वमतोऽन्यथा शीर्णगुन्तन्तु सक्षारं पित्तलं कफवातजित् रोचनं दीपनं हृद्यम् अष्टिलानाहनुत्लघु मृणालबीसशालूक कुमुदोत्पलकन्दकं नन्दीमाशककेलूट शृङ्गाटककसेरुकम् क्रौञ्चादनं कलोड्यं च वृक्षं ग्राही हिमं लकुरु कलम्बनालिकामार्श कुटिञ्जरकुतुम्बकं चिल्लीलट्वाकलोणिका कुरुटकगवेदुकं
जीवंती झुंझुवेड गज यव शाक सुवर्चलाः आलुकानि च सर्वाणि तथा सुप्यानि लक्ष्मणम् स्वादुरुक्षं सलवणं वातश्लेष्मकरं गुरु शीतलं सुष्टविन्मुत्रणं प्रायो विष्टभ्यजीर्यति स्विन्नं निष्पीडितरसं स्नेहाढ्यन्नातिदोषलम्। लघुपत्रा तु या चिल्ली सा वास्तुक समामता तरकारी वर्णं स्वादु सतिक्तं कफवातृचित् वर्षाभोकालशाकैच सक्षारं कटुतिक्तकं दीपनं वेदनं हन्ति गरशोफकफानिलान् दीपनः कफवातघ्ना चीरबिल्वाङ्कुराहसराः शतावर्यङ्कुरास्तिक्ता वृषा दोषत्रयापहाः वृक्षो वंशकैरस्तु विदाहीवातपित्तलाः पत्तुरोदीपनस्तिक्तः प्लीहार्षकफवातजित् कृमिकासकफोत्लेदान् कासमर्दोजयेत्सराः वृक्षोष्णमम्लकौसुम्बं गुरुपित्तकरं सरम् गुरुष्णं सार्षवं बद्ध पिण्मुत्रं सर्वदोषकृत् यद्बालमव्यक्तरसं किञ्चिच्छारं सतिक्तकं तन्मूलकं दोषहरं लघु सोष्णं नियच्छति गुल्मकाशयश्वास व्रणनेत्रगलामया स्वराग्निसादोदावर्त पीनसांश महत्पुनाः रसे पाके च कटुकं उष्णवीर्यं त्रिदोषकृत् गुर्वभिषन्दी च स्निग्ध सिद्धं तदपि वातजित् वातश्लेष्महरं शुष्कं सर्वं आवन्तु दोषलं कटुष्णो वातकफः पिण्डालु पित्तवर्धनाः कुठेर शिग्रु सुरस सुमुखा सुरी भुसृणम् फणिजार्जक जंबीर प्रभृति ग्राहिशालनम् विदाहि कटुरुक्षोष्णं रुद्यन्दीपनरोचनम् दृक्शुक्र कृमि तीक्ष्णं दोषो क्लेशकरं लघु हिद्माकाश विषश्वास पार्श्वरूपति गन्धः सुरसः सुमुखो नाति विदाहि गरशोफः आदिकातिक्तमधुरा मुद्रलान च पित्तकृत् लशुनो वृषतीक्ष्णोष्णः कटुबाकरसासराः रुद्यकेशो गुरुवृषः स्निग्धो रोचनदीपनाः भग्नसन्धानकृद्बल्यो रक्तपित्तप्रदूषणाः किलासकुष्ठगुल्माशो मेहकृमिकफानिलान् सहिद्मापीनसश्वास कासान् हन्ति रसायनम् पलाण्डुस्तद्गुणन्यूनः श्लेष्मलोनातिपित्तलाः कफवाताशसाम्पत्यः स्वेदेऽभ्यवृतौ तथा तीक्ष्णो गुञ्जनको ग्राही पित्तिनां हितकृत्नसः दीपनः सुरणो रुच्यः कफग्नो विशदो लघुः विशेषादर्शसाम्पत्यः भूकन्दस्त्वतिदोषलाः पत्रे पुष्पे फले नाले कन्दे च गुरुताक्रमात् वराशाकेषु जीवन्ति साशपन्त्ववरं परम् इति शाकवर्गः अथ फलवर्गः द्राक्षाफलोत्तमा वृषा चक्षुषा सृष्टमुत्रविट् स्वादुपाकरसा स्निग्धा सकषाया हि मा गुरुः निहन्त्यनिलपित्तास्र तिक्तास्य त्वमदात्यान् तृष्णाकाशमश्वास स्वरभेदक्षतक्षयान् उद्रिक्तपित्तान् जयति त्रिन्दोषान् स्वादुदाडिमम् पित्ताविरोधिनात्युष्णम् अम्लं वातकफापहम् सर्वं हृद्यं लघु स्निग्धं ग्राही रोचनदीपनं मोचखर्जूरपनस नारिकेलपरूषकम् आम्राततालकाश्मर्य राजादनमधूकजं सौवीरबदराकोल फल्गुश्लेष्मातपोद्भवम् वातामाभिषुकाक्षोड मुकुलकनिकोचकम् उरुमाणं प्रियालं च गृहणं गुरुशीतलम्
दाहक्षतक्षयहरं रक्तपित्तप्रसादनं स्वादुपाकरसंस्निग्धं विष्टम्बिकफशुक्रकृत् फलन्तु पित्तलन्तालं सरं काश्मर्यजं हिमं शकृत्मूत्रविबन्धघ्नं केशं मेद्यं व्रसायनं वातामाद्युष्णवीर्यन्तु कफपित्तकरं सरं परं वातहरं स्निग्धम् अनुष्णन्तु प्रियालजं प्रियालमज्जा मधुरो वृषा पित्तानिलापः कोलमज्जा गुणैस्तद्वत् तृच्छर्दीकासजिच्छसः पक्वं सुदुर्जरं बिल्वं दोशलं पूतिमारुतं दीपनं कफवातघ्नं बालं ग्राह्युभयं च तत् कपित्थमामं कण्ठघ्नं दोशलं दोषघातितु पक्वं हिद्मा ममतुजित् सर्वं ग्राही विशापहं जाम्बवङ्गुर्विष्टम्बी शीतलं वृषवातलं संग्राही मूत्रशक्रूत संग्राही मूत्रशक्रुतो प्रकण्ठं कफपित्तजित् वातपित्तासकृद्बालं बद्धास्ति कफपित्तकृत् पूर्वाम्रं वातजित्पक्वं स्वाद्वाम्लं कफशुक्रकृत् वृक्षाम्लं ग्राहिरुक्षोष्णौ वातश्लेष्महरौ लघु शम्यागुरुष्णं केशघ्नं वृक्षं पीलूतु पित्तलं कफवातहरं भेदि प्रियाशक्रुमिगुल्मनुत् सतिक्तं स्वादु यत्पीलु नात्युष्णं तत्तिदोषजित् त्वक्तिक्तकटुका स्निग्धा मातुलुङ्गस्य वातजित् बृहणं मधुरं मांसं वातपित्तहरं गुरु लघुतत्केसरं कास श्वासहिद्मामदातया आस्यशोषानिलश्लेष्म विबन्धच्छर्द्यरोचकान् गुल्मोदरार्षशूलानि मन्दाग्नित्वञ्च नाशयेत् भल्लातकस्य त्वग्मांसं बृहणं स्वादुशीतलम् तदस्त्यग्निसमं मेद्यं कफवातहरं परं स्वाद्वम्लं शीतमुष्णञ्च द्विधा पालेव तं गुरु रुच्यमत्यग्निशमनं रुच्यं मधुरमारुकं पक्वम् आशुजरां याति नात्युष्णगुरुदोषलं द्राक्षापरुषकञ्चार्दम् अम्लं पित्तकफप्रदं गुरुष्णवीर्यं वातगुणं सरं सकरमर्दकम् तथाम्लं कोलकर्कन्दु लघुचाम्रातकारुकम् ऐरावतं दन्तषठन् सतुदं मृगलिण्डिकं नातिपित्तकरं पक्वं शुष्कञ्च करमर्दकम् दीपनं भेदनं शुष्कम् अम्लिकाकोलयो फलं तृष्णाश्रमक्लमच्छेदि लघुष्टं कफवातयो फलानाम् अवरं तत्र लघुजं सर्वदोषकृत् हिमानलोष्णदुर्वात व्याललालादिदूषितम् हिमानलोष्णदुर्वात व्याललालादिदूषितं जन्तुजुष्टं जले मग्नं अभूमिजम् अनार्तवम् अन्यदान्यतं हीन वीर्यं जीर्णतयाति च धान्यं त्यजेत्तथा शाकम् क्षसिद्धम् अकोमलम् असञ्जातरसं तद्वत् शुष्कं चन्यत्र मूलकात् प्रायेण फलमप्येवं तथा बिल्ववर्जितम् इति फलवर्गः अथ औषधवर्गः विश्यन्दीलवणं सर्वं सूक्ष्मं सुष्टमलं मृदु वातघ्नं पाति तीक्ष्णोष्णं रोचनं कफपित्तकृत् सैन्धवं तत्र सस्वादु वृषं रुद्यन्त्रिदोषनु लघ्वनुष्णं वृषपथ्यम् अविदायग्निदीपनं लघुसौवर्षलं हृद्यं सुगन्ध्युद्गारशोधनं कटुपाकं विबन्धघ्नं दीपनीयं रुचिप्रदम् उद्वादकफवातानु लोमनं दीपनं बिडं विबन्धानाविष्टम्भ शूलगौरवनाशनम् विपाके स्वादु सामुद्रं गुरुश्लेष्मविवर्धनं सतिक्तकटुकक्षारं तीक्ष्णम् उत्क्लेदि चोद्भिदं कृष्णे सौवर्चलगुणा लवणे गन्धवर्जिताः रोमकं लघुपांसुत्थं सक्षारं श्लेष्मलं गुरु
लवणानां प्रयोगे कूपसंधवादी प्रयोजये गुल्मरुद्ग्रहणी पाण्डु प्लीहा नाह गलामयान श्वासाशकफकासांश शमयेद्यवशूकजाः क्षारा सर्वश्च परमं तीक्ष्णोष्ण कृमिजित् लघु पित्ता सुदूषण पाकी छेद्य रुद्यो विदारणाः अपथ्या कुटुलावण्या शुक्रो जश्केश चक्षुषाम् हिंगुवातकफानाः शूलग्नं पित्तकोपनं कटुपाकर संवृज्जन् दीपनं पाचनं लघु कषाया मधुरा पाके रुक्षा विलवणा लघु दीपनी पाचिनी मेद्या वयसस्थापनी परम उष्णवीर्या सरायुष्या बुद्धीन्द्रियबलप्रदा कुष्ठवैवर्ण्यवैश्वर्य पुराण विषमज्वरान् शिरोक्षिपाण्डुरुद्रोग कामला ग्रहणी गदान् सशोषशोफातिसारमेदमोहवमिक्रिमेन् श्वासकासप्रसेकार्ष प्लीहानाहगरोदरं विबन्धं स्रोतसाङ्गुल्मं गुरुस्तम्भम् अरोचकम् हरितकी जये व्याधिं सांसांश कफवातजान् तद्वत् आमलकं शीतं अम्लं पित्तकफापहं कटुपाके हिमं केशं अक्षम् ईषच्च तद्गुणम् इयं रसायनवरा विफलाक्षामयापहा रोपणी त्वग्गदक्लेद मेदो मेह कफासृजित् सकेसरं चातुर्जातं त्वक्पत्रैलं त्रिजातकम् पित्तप्रकोपी तीक्ष्णोष्णौ रुक्षं रोचनदीपनम् रसे पाके च कटुकं कफग्नं मरिचं लघु श्लेष्मला स्वादुशीतार्द्रा गुर्वी स्निग्धा च पिप्पली सा शुष्का विपरीतात् स्निग्धा दुश्चा रसे कटुः स्वादुपाकानिलश्लेष्म श्वासकासापहासरा न तामत्युपयुञ्जीत रसायन विधिं विना नागरं दीपनं दृश्यं ग्राही रुद्यं विबन्धनुत् रुच्यं लघु स्वादुपाकं स्निग्धोष्णं कफवातजे तद्वत् आदकमेतच्च त्रयं त्रिकटुकं जये सोल्याग्निसदनश्वास कासश्लीपदपीनसां चविका पिप्पली मूलं मरीचाल्पान्तरैर्गुणम् मरीचाल्पान्तरं गुणैः चित्रकोऽग्निसमपाके शोफार्षकृमिकुष्ठः पञ्चकोलकमेतच्च मरीचेन विना स्मृतं गुल्मप्लीहोदरानाः शूलग्नं दीपनं परम् बिल्वकाश्मर्यतरकारी पाटलाटिण्टुकैर्महत् जयेत्कषायतिक्तोष्णं पञ्चमूलं कपानिलो रस्वं बृहत्यंशुमती द्वयगोक्षूरकैस्मृतं स्वादुपाकरसं नाति शीतोष्णं सर्वदोषजित् बला पुनर्नवैरण्ड शुर्भपर्णीद्वयेन तु मध्यमं कफवातघ्नं नातिपित्तकरं सरम् अभीरुवीरा जीवन्ति जीवकर्षभकैस्मृतं जीवनाख्यन्तु त्वक्षुष्यं वृक्षं पित्तानिलापहम् तृणाख्यं पित्तजिद्दर्भ कासेक्षुषरशालिभिः इति औषधवर्गाः शूकशिम्बीजपक्वान्न मांसशाकफलौषधैः वर्गितैरन्नलेशोऽयम् उक्तो नित्योपयोगिकाः इति श्रीवैद्यपतिसिंहगुप्तसूनु श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायां सूत्रस्थाने अन्नस्वरूपविज्ञानीयो नाम षष्ठोऽध्यायः. सो थैंक यू वेरी मच जमदारे मैडम. दिस इज 15th ऑफ फेब्रुवरी 17 एंड टुडे वी हैव कंप्लीटेड चैप्टर नंबर 5 एंड 6 एंड फ्रॉम द नेक्स्ट टाइम वी विल स्टार्ट अष्टांग हृदय सूत्रस्थान चैप्टर नंबर 7. थैंक यू वेरी मच.